इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। श्री गुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमी यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। प्रथमाध्यायस्य तृतीयः पादः। प्रथमाध्यायस्य प्रथमे पादे विधेः प्रामाण्यं निरूपितं धर्मे। द्वितीयाध्याये तु विध्यतिरिक्तस्य वेदभागस्य अर्थवादस्य वा मन्त्रस्य वा धर्मे प्रामाण्यं निरूपितं। तदधुना वेदातिरिक्तस्य स्मृतेः शिष्टाचारस्य च धर्मे प्रामाण्यम् अस्ति इति निरूप्यते। तथा च अस्मिन् पादे तृतीये पादे वेदातिरिक्तस्य वेदमूलकत्वेन प्रामाण्यं निरूप्यते, स्मृतिशिष्टाचारयोः प्रामाण्यं निरूप्यते इति पादसङ्गतिः अस्ति। अध्यायसङ्गतिस्तु स्पष्टा वर्तते, धर्मप्रमाणनिरूपणम् इति। पूर्वाधिकरणेन अस्य अधिकरणस्य का संगतिः अस्ति इति चेत् उपजीवकभावसंगतिः वर्तते। कथं पश्यन्तु, स्मृतेः प्रामाण्यं वेदमूलकत्वेन इति अग्रे निरूपयिष्यते। तत्र वेदः मूलम् इत्येव उच्यते, न तु विधिः इति। कुतः? क्वचित् स्मृति विहित कर्मणः मूलम् अर्थवादोऽपि भवति, मन्त्रोऽपि भवति। उदाहरणतया आत्मार्थं न पाकः कर्तव्यः, केवलम् आत्मार्थम्। एकः अन्नं न भुञ्जीत इत्यपि वर्तते स्मृतिः। न पचेदन्नम् आत्मनः इति स्मृतिः वर्तते इति प्रदर्श्यते। अस्याः स्मृतेः मूलभूतवेदः कः इत्युक्ते न विधिः किन्तु मन्त्रः। मोघमन्नं विन्दते अप्रचेताः इति मन्त्रः एव मूलम् इत्युच्यते। तर्हि सर्वत्र विधिः एव स्मृतिविहितकर्मणः मूलम् इति वक्तुं न शक्यते। अतः मन्त्रः वा अर्थवादो वा विधिर्वा कश्चन वेदभागः एव मूलं भवति स्मृतिविहितकर्मणः इति ज्ञायते। तथा च अस्य सर्वस्य निरूपणानन्तरं तत्रापि विशिष्य मन्त्रस्य प्रामाण्यनिरूपणानन्तरं स्मृतेः प्रामाण्यं निरूप्यते। कुतः? तदुपजीव्यैव स्मृतेः प्रामाण्यं वर्तते इत्यतः। अस्मिन् अधिकरणे विषयसङ्ग्रहार्थं श्लोकद्वयं रचितमस्ति। अष्टकादिस्मृतेः धर्मे न मात्वं मानताथवा निर्मूलत्वात् न मानं सा वेदार्थोक्तौ निरर्थता वैदिकै स्मर्यमानत्वात् संभाव्या वेदमूलता विप्रकीर्णार्थ संक्षेपात् सार्थत्वादस्ति मानता इति। अष्टकाः कर्तव्याः इत्यादि स्मृतिवाक्यं न धर्मे प्रमाणम् इति पूर्वपक्षी प्रतिज्ञां करोति। अष्टकाः कर्तव्याः इति स्मृतिवाक्यम् अनया स्मृत्या
अष्टकाश्राद्धं विधीयते तथा च एतद्वाक्यं न धर्मे प्रमाणम्। कुतः? पौरुषेयवाक्यत्वे सति मूलप्रमाणरहितत्वात्। अत्र विशिष्टः कश्चन हेतुः पूर्वपक्षिणा उच्यते। पौरुषेयवाक्यत्वे सति मूलप्रमाणरहितत्वात्। स्मृतिः पौरुषेया वर्तते इत्यत्र विवादो नास्ति। कुतः? याज्ञवल्क्यस्मृतिः, गौतमस्मृतिः, मनुस्मृतिः इत्येवम् अस्माभिः उच्यते। तत्र याज्ञवल्क्य प्रणीता स्मृतिः याज्ञवल्क्यस्मृतिः एवं मनुना प्रणीता स्मृतिः मनुस्मृतिः इति स्पष्टम् अवगम्यते स्मृतेः पौरुषेयत्वम्। एवं मूलप्रमाणरहितत्वं च वर्तते इति पूर्वपक्षी कथयति। अर्थात् अस्याः स्मृतेः मूलं प्रमाणं किमपि नास्ति। अत एव विप्रलम्भकवाक्यवत् इदम् अप्रमाणम् इति वदति। विप्रलम्बो नाम विसंवादः इत्युक्ते वञ्चनया प्रयुक्तं वाक्यमिदम्। कश्चित् वञ्चयितुं तत्र फलानि सन्ति इति वदति इति चिन्तयन्तु। तर्हि तादृशं वाक्यं न प्रमाणं भवति। तद्वदेव इदं वाक्यं मूलप्रमाणरहितं पुरुषनिर्मितं च वर्तते। अतः इदं वाक्यं स्मृतिवाक्यं न प्रमाणं धर्मे इति वदति। अत्र विशिष्टः हेतुः उक्तः। तत्र पौरुषेयवाक्यत्वम् इति विशेषणं मूलप्रमाणराहित्यं विशेषमिति चिन्तयतु। मूलप्रमाणराहित्यं तु नास्ति इति सिद्धान्ती निरूपयेत्। कथं निरूपयेत् तदपि पश्यन्तु। मूलप्रमाणरहितत्वम् इति यदुक्तं तत् न समीचीनं, वेदः एव मूलः इति कदाचित् सिद्धान्ती कथयेत्। अथापि स्मृतेः प्रामाण्यं निरूपयितुं न शक्यते सिद्धान्तिना इति पूर्वपक्षी कथयति। कथं? मूलप्रमाणं तु प्रदर्शितम्, अथापि कथं स्मृतेः वैयर्थ्यम् इति चेदुच्यते पूर्वपक्षिणा। पश्यतु, यदि वेदः एव मूलं स्मृतेः तर्हि साक्षात् सः वेदः लभ्यते एव। एवं स्थितौ किमर्थं स्मृतेः रचना व्यर्थं भवति? अतः अत्र वैयर्थ्यरूप अप्रामाण्यं भवति। अर्थात् अज्ञातज्ञापकत्वं न सिद्ध्यति इत्यर्थः। तदेव अत्र वदति। अथ मूलप्रमाणवत्वाय, अथ यदि सिद्धान्ती एवं मूलप्रमाणम् अस्य वर्तते इति साधयितुम् इच्छति तर्हि अन्यः दोषः प्रसज्येत इति अभिप्रायः। अथ मूलप्रमाणवत्वाय वेदार्थः एव स्मृतिभिः उच्यते इति मन्येथाः त्वं, तर्हि वेदेनैव तदर्थस्य अवगतत्वात् इयं स्मृतिः अष्टकादिस्मृतिः अनर्था स्यात्। अथापि स्मृतेः वेदार्थ अनुवादकत्वमस्ति किल, तत् प्रयोजनमस्तु इति चेत् तत् प्रयोजनं भवितुमर्हति, प्रमाणं भवितुं नार्हति। कुतः? अज्ञातज्ञापकत्वं नास्ति, सिद्धार्थबोधकत्वमेव वर्तते इति कथयति। तदानीं वेदार्थबोधकत्वे अनुवादकत्वे अनुवादकत्वात् अप्रामाण्यं कदाचित् प्रयोजनं किमपि स्यात्। स्मारकं वर्तते इदं स्मृतिवाक्यमिति, अथापि प्रामाण्यं तु न सिद्ध्यति इत्यभिप्रायः। एवं पूर्वपक्षे प्राप्ते सिद्धान्तिना उच्यते विमता स्मृतिः वेदमूला वैदिकमन्वादि प्रणीत स्मृतित्वात् उपनयन अध्ययनादि स्मृतिवत् अनुमान प्रमाणेन वेदमूलकत्वं स्मृतेः अवगम्यते इति निरूपयति, अनुमानं च प्रदर्शयति। विमता स्मृतिः वेदमूला, को हेतुः तत्र? वैदिकमन्वादि प्रणीत स्मृतित्वात्। याज्ञवल्क्यः अथवा मनुर्वा कीदृशः वर्तते?
वेदैकप्रमाण अभ्युपगन्ता अस्ति। वेदबोधितमार्गेणैव प्रवर्तन्ते एते ऋषयः स्मृतिकर्तारः। तर्हि तैः निर्मितत्वादेव अस्याः स्मृतेः वेदमूलकत्वम् अवगम्यते। वैदिकमन्वादिप्रणीतस्मृतित्वात् उपनयन अध्ययनादिस्मृतिवत् उपनयन विधायिका काचन स्मृतिः उपलभ्यते। अष्टवर्षं ब्राह्मणम् उपनयीत तमध्यापयीत इत्यादि। एवम् अध्ययन स्मृतिः अपि लभ्यते। तादृशस्मृतेः प्रामाण्यं वर्तते एव मूलभूत श्रुत्युपलम्भात्। तथा च तद्वत् अत्रापि समग्रस्मृतेः प्रामाण्यं वर्तते वेदमूलकत्वेन वैदिकमन्वादिप्रणीतत्वात्। अत्र स्मृतिः पक्षः, तस्य वेदमूलकत्वं साध्यं, हेतुः वैदिकमन्वादिप्रणीतस्मृतित्वं, दृष्टान्तः उपनयनादिस्मृतिः। तर्हि अस्माकं कश्चन प्रश्नः भवेत्, पक्षः दृष्टान्तश्च समानः वर्तते इति। अत्र एवम् अस्माभिः अवगन्तव्यम्, अवच्छेदकावच्छेदेन साध्यं साधयितुं सामानाधिकरण्येन सिद्धिः न प्रतिबन्धिका भवति। अतः अत्र सकला स्मृतिः पक्षं वर्तते। तत्र यस्मिन् अंशे वेदमूलकत्वं स्मृतेः सिद्धं तदंशमादाय दृष्टान्तः प्रदर्श्यते इति कृत्वा क्लेशो नास्ति। एतत् सर्वं मनसि निधायैव ग्रन्थकर्ता इदम् अनुमानम् अत्र उल्लिखितं वर्तते। विमता स्मृतिः वेदमूला वैदिकमन्वादिप्रणीतस्मृतित्वात् उपनयन अध्ययनादिस्मृतिवत्। अनेन अनुमानेन स्मृतेः वेदमूलकत्वं सिद्धम्। भवतु वेदमूलकत्वम् एतत् सर्वम् अङ्गीकृत्य एतदुपरपि पूर्वपक्षिणा कश्चन दोषः उक्तः। इत्युक्ते वेदमूलकत्वम् उच्यते चेदपि स्मृतेः प्रामाण्यं नास्ति, वेदस्यैव सत्त्वात् तस्य निरर्थकत्वमेव तस्याः स्मृतेः निरर्थकत्वमेव सम्पद्येत इति उक्तम्। तस्य उत्तरं सिद्धान्तिना उच्यते, न च वैयथ्यं शङ्कनीयम् अस्मदादीनां प्रत्यक्षेषु परोक्षेषु च नानावेदेषु विप्रकीर्णस्य अनुष्ठेयार्थस्य एकत्र संक्षिप्यमाणत्वात्। स्मृतेः प्रयोजनवत्वं कथम् इति चेत्, वेदे तत्र इत्यस्य अभिप्रायः विधौ, क्वचित् अर्थवादे, क्वचित् मन्त्रे वा कश्चन अनुष्ठेयपदार्थः निरूपितः स्यात्, तद् अस्माभिः अवगन्तुं न शक्यते। तत् ऋषिभिः स्मृतौ उल्लिखितं वर्तते। तत् इदमेव विप्रकीर्णम् इति पदेन उच्यते। तत्र विप्रकीर्णस्य अनुष्ठेयपदार्थस्य उल्लेखः स्मृतौ क्रियते। किञ्च एकस्मिन्नेव वेदे, इत्युक्ते कृष्णयजुर्वेदः इति चेत् तत्र बह्व्यः शाखाः भवन्ति। सर्वासु के पदार्थाः अनुष्ठेयाः बोधिताः वर्तन्ते इति कथं वयं जानीमः? एकस्मिन्नेव वेदे ईदृशी गतिः चेत् एतदतिरिक्ततया ऋग्वेदे वा सामवेदे वा अन्यत्र वा अथर्वणवेदे वा यत्किञ्चित् विहितं स्यात् तत् कथं वयं जानीमः? नैव जानीमः। तस्य समग्रस्यापि सङ्कलनं कृत्वा ऋषिभिः एकत्र क्रोडीकरणं कृतं वर्तते। सा एव स्मृतिः इत्युच्यते। स्मृतिग्रन्थः स एव। तर्हि प्रयोजनं वर्तते। इदम् अस्माभिः लोकेऽपि अवगन्तुं शक्यते। याज्ञवल्क्यस्मृतिः, एवं मनुस्मृतिः इत्येवं गौतमस्मृतिः इत्येवं पृथक् पृथक् स्मृतिग्रन्थाः वर्तन्ते। अथापि क्वचित् एतादृशः ग्रन्थः लभ्यते, स्मृतिग्रन्थसङ्ग्रहः, सकलस्मृतिग्रन्थसङ्ग्रहः इति वर्तते। तस्य ग्रन्थस्य प्रयोजनं किम्?
कुतः एवं पृच्छ्यते इत्युक्ते पृथक् पृथक् स्मृतिग्रन्थः वर्तते। एवं सति किमर्थं सकलस्मृतिसङ्ग्रहः कश्चन अपेक्षितः वा इति चेत् अपेक्षितः एव। एकस्मिन् अनुष्ठेये पदार्थे उदाहरणतया आचमनम् यदि स्वीकुर्मः, तत् कथं कर्तव्यं, कुत्र कीदृशप्रकारः विहितः, कस्मिन् वेदे कीदृशप्रकारः उक्तः, कस्यां स्मृतौ कीदृशप्रकारः उक्तः इति समग्रस्यापि एकत्र सङ्कलनं सकलस्मृतिसङ्ग्रहाख्ये ग्रन्थे कृतः वर्तते। इदमेव तस्य प्रयोजनं। तद्वत् अत्रापि स्मृतिग्रन्थविषये एव अस्माभिः एवं चिन्त्यते चेत् वेदविषये किं प्रष्टव्यमस्ति? अवश्यं सर्वत्र विधीयमानानां पदार्थानाम् एकत्र सङ्कलने महत् प्रयोजनं वर्तते एव। तदेव मनसि निधाय ग्रन्थकारः वदति, न च वैयर्थ्यं शङ्कनीयम् अस्मदादीनां प्रत्यक्षेषु परोक्षेषु च नानावेदेषु विप्रकीर्णस्य अनुष्ठेयार्थस्य एकत्र संक्षिप्यमानत्वात्। तस्मात् इयं स्मृतिः धर्मे प्रमाणम् इति एतावता सिद्धान्तः उक्तः। अयं समग्रोऽपि विषयः श्लोकद्वये सङ्गृहीतः वर्तते। अष्टकादिस्मृतेः मात्वम्, अष्टकादिस्मृतेः धर्मे न मात्वम्, धर्मे प्रामाण्यं नास्ति, अथवा मानता प्रामाण्यम् अस्ति किम् इति पक्षद्वयं कोटिद्वयं प्रदर्श्यते। न मात्वम् यस्माद् आदौ उक्तं तस्मात् पूर्वपक्षः अयम् इति अवगम्यते। तत्र पूर्वपक्षे युक्तिः उच्यते निर्मूलत्वात् न मानं, सा स्मृतिः निर्मूलत्वात् मूलप्रमाणरहितत्वात् न मानं न प्रमाणं धर्मे। यदि वेदः एव मूलं तर्हि वेदार्थोक्तो निरर्थता। वेदेनैव सः अर्थः उक्तः चेत् अस्य किं प्रयोजनम्? अस्याः स्मृतेः अस्य स्मृतिग्रन्थस्य किं प्रयोजनं? किमपि नास्ति इत्यभिप्रायः। एवं पूर्वपक्षमुक्त्वा सिद्धान्तः निरूप्यते। वैदिकैः स्मर्यमाणत्वात् सम्भाव्या वेदमूलता वैदिकैः शिष्टैः वेदप्रमाण अभ्युपगन्तृभिः मन्वादिभिः ऋषिभिः स्मर्यमाणत्वात् स्मृतेः रचितत्वात् वेदमूलता सम्भाव्या, वेदमूलता अनुमीयते। तर्हि स्मृतेः प्रामाण्यं कथञ्चित् अस्ति इत्युक्ते वेदमूलत्वेन प्रामाण्यं वर्तते। प्रयोजनवत्वमस्ति वा, अज्ञातज्ञापकत्वमस्ति वा इति चेत् अस्ति। विप्रकीर्णार्थसङ्क्षेपात् तत्र तत्र विद्यमानाः अर्थाः एकत्र निरूप्यन्ते, अथवा ज्ञातुम् अशक्याः अर्थवाद उन्नेयाः विधयः वा मन्त्रेण उन्नेयाः वा पदार्थाः एकत्र संक्षिप्यन्ते इति कृत्वा अस्ति मानता विप्रकीर्णार्थसङ्क्षेपात् सार्थत्वात् सप्रयोजनवत्वात् अस्ति प्रामाण्यं मानता इति भाट्टमतानुसारेण अधिकरणरचना कृता। अग्रे प्राभाकरमतानुसारेण अधिकरणस्य रचना क्रियते। अस्मिन्नेव अधिकरणे मतान्तरेण पूर्वोत्तरपक्षौ आह। नमास्मार्ताष्टकाङ्गत्वात् याञ्जना इति मन्त्रगीः तन्न स्मृतेर्मूलवेदे अनुमिते मात्वसम्भवात्। याञ्जनाः प्रतिनन्दन्ति इत्ययं मन्त्रः अष्टकाश्राद्धस्य अङ्गम्। अत्र याञ्जनाः प्रतिनन्दन्ति इति वेदमन्त्रः वर्तते, तत्र विवादो नास्ति। अयं मन्त्रः अष्टकाश्राद्धाङ्गं भवति। तत् कथम् अवगम्यते? तत्र किञ्चित् विनियोजकं वाक्यं श्रुतिवाक्यम् अस्ति इति चिन्तयन्तु, अथवा लिङ्गप्रमाणेन अर्थगतसामर्थ्येन अयं मन्त्रः अष्टकाश्राद्धाङ्गं भवति इति अवगम्यते। पश्यन्तु,
याञ्जनाः प्रतिनन्दन्ति रात्रिं धेनुमिवायतीम् इति मन्त्रः वर्तते। तत्र रात्रिशब्दः वर्तते, रात्रिकालः प्रकाश्यते। रात्रिकाले क्रियमाणं श्राद्धं तु इदमेव अष्टकाश्राद्धं वर्तते। इदं च श्राद्धं स्मृत्या विहितं। तर्हि अर्थगतसामर्थ्यमादाय अयं मन्त्रः अष्टकाश्राद्धाङ्गम् इति अवगम्यते स्पष्टम्। एवम् अर्थावगमनोत्तरम् अस्माभिः किं क्रियते? श्रुतिः कल्प्यते। यान् जनाः प्रतिनन्दन्ति इत्ययं मन्त्रः अष्टकाश्राद्धाङ्गम् इति श्रुतिः कल्प्यते। प्रक्रिया तु अस्माभिः न्यायप्रकाशादिग्रन्थेषु बहुशः दृष्टः वर्तते। तर्हि एतादृशस्मृतिः न प्रमाणम् इति पूर्वपक्षी कथयति। कुतः? अयं मन्त्रः कस्य अङ्गमित्युच्यते इति चेत् स्मृत्या विहितकर्मणः अङ्गमिति। स्मृतेः प्रामाण्यमेव नास्ति इति पूर्वपक्षिणः अभिप्रायः। यान् जनाः प्रतिनन्दन्ति इत्ययं मन्त्रः अष्टकाश्राद्धस्य अङ्गम्। तच्च श्राद्धं स्मार्तं श्रुतिविहितं। न हि तस्य प्रतिपादकं वेदवाक्यम् उपलभामहे। तस्य स्मार्तविहित अष्टकाश्राद्धस्य मूलभूता श्रुतिः अथवा तस्य प्रतिपादकं किञ्चित् वाक्यं न तस्य प्रतिपादकं। तस्य इत्युक्ते अष्टकाश्राद्धस्य स्मार्तस्य प्रतिपादकं वेदवाक्यम् उपलभामहे, न प्राप्नुमः वेदे। तस्मात् इदं मन्त्रवाक्यं न धर्मे प्रमाणं। पश्यन्तु, अनेन पूर्वपक्षिणा किमुच्यते? स्मृतेः अपि प्रामाण्यं नास्ति इत्युच्यते, मन्त्रस्यापि अर्थात् वेदस्यापि धर्मे प्रामाण्यं नास्ति इति कथञ्चित् निरूप्यते। उभयोः अपि प्रामाण्यं नास्ति इति पूर्वपक्षिणः अभिप्रायः। इति चेत् न इति सिद्धान्तः। तन्मूलस्य स्मृतिमूलस्य वेदस्य अनुमेयत्वात् अनुमानप्रमाणगम्यत्वात्। किं तदनुमानं? पूर्वं यत् प्रदर्शितं तदेव। विमता स्मृतिः वेदमूला वैदिकमन्वादिप्रणीतत्वात् उपनयन अध्ययन स्मृतिवत् इति इदमेव अनुमानं तत्र प्रमाणं। तन्मनसि निधाय वदति अनुमानं च दर्शितं। तस्मात् असौ मन्त्रः धर्मे प्रमाणं। वेदभागस्य मन्त्रस्यापि धर्मे प्रामाण्यं वर्तते। वेदमूलत्वेन स्मृतेः अपि अष्टकाश्राद्ध बोधिकायाः स्मृतेः अपि प्रामाण्यं वर्तते इति निरूपयति। अयं समग्रोऽपि विषयः श्लोके सङ्गृहीतः वर्तते। नमास्मार्ताष्टकाङ्गत्वात् याञ्जना इति मन्त्रगीः। याञ्जना इति मन्त्रगीः मन्त्रश्रुतिः विनियोजिका श्रुतिः लिङ्गप्रमाणकल्पिता श्रुतिर्वा। नमा प्रमाणं नास्ति। कुतः? स्मार्त अष्टकाङ्गत्वेन विनियुक्तत्वात्। तन्न तथा नास्ति, प्रामाण्यं वर्तते मन्त्रस्यापि एवं स्मृतेश्च। कथं? स्मृतेः मूलवेदे अनुमिते मात्तसंभवात्। स्मृतेः मूलभूता श्रुतिः अनुमीयते, अनुमानेन अवगम्यते। अनुमिते वेदमूले तदानीं स्मृतेः मात्वसंभवात्, स्मृतेः प्रामाण्यसंभवात् इति समन्वयः। अनेन श्लोकेन प्राभाकरमतमपि सम्यक् निरूपितं वर्तते। एतावता इदम् अधिकरणं समाप्तिमिति। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।